ओम नमः शिवाय ओम नमः शिवाय या फला निर्या फला पुष्पाया पुष्पनीः बृहस्पति चतुस्थानम कुंजलपुंसः ओमाश्वर स्वामी नमः बलोदक स्नपयामि ओम नील आभूयिष्ठावयो गोस्थानभूतले उदातः महेर्णाय चक्षुषे योगतयोरतः तस्य बाल्ये देवनः उदतीर्णमातरः तस्माः अरन्दमावः यस्सक्षे जिन्वतः आपो जनजयाचनः चितोदक स्नानं समर्पयामि अतः सिद्धोदकम् ओम वामदेवाय नमः सिद्धोदकस्नानं समर्पयामि ओम अस्य श्री रुद्रस्य प्रश्नस्य अघोरर्थे अनुष्ठुप्छन्दः सङ्कर्षमूर्ति स्वरूपो योतारादित्य कर्मपुण्यक्षणे च विलो देवता नमः शिवाय इति बीजं नमः शिवतराय इति शक्तिः महादेवाय इति कीलकम् श्री शाम्प्रसदा शिवप्रसादसिद्ध्यर्थे अभिषेके विनियोगः ओम नमः शम्भवे च अग्निहोत्रात्मने अनुष्ठाभ्यां नमः ओम दशपूर्णमासात्मने दक्षिणेभ्यां नमः ओम चातुर्मासात्मने मध्यमाभ्यां नमः ओम निरूढवशुबन्धात्मनामिकाभ्यां नमः ओम ज्योतिषोमात्मने गणिष्ठिकाभ्यां नमः सर्वपुत्रात्मने कर्कटकर्विष्ठाभ्यां नमः ओम अग्निहोत्रात्मने हृदयाय नमः ओम दशपूर्णमासात्मने शिरसे स्वाहा ओम चातुर्मासात्मने शुक्राय वषट् ओम निरूढवशुबन्धात्मने कवचाय ज्योतिषोमात्मने भूतवस्तु रोगनिधिबन्धः ज्ञानं स्वम् आपातारणवस्तरान्तपूर्ण ब्रह्माण्डमाविस्मृत् ज्योतिष्कालिकलिङ्गमोदविलसत्पूर्णेन्दुकान्तामृतैः अस्तोकामृतबीजबीजमनिशं रुद्राणवातार्जवं ध्यायेतीक्षरसिद्धये द्रौपदमित्रोनित्ये शिवं ब्रह्माण्डव्यापदेहावश्यमरुता भाषमानाभृङ्गैः पञ्चैकालाकवत्सादिष्कलाश्चन्द्रघोरिन्द्रहस्ताः रुद्रासी रुद्रसूक्तप्रकटितुवानप्रेष्यन्तु सौख्यम् ओम सत्यमेमयेषमे ओम गणानां त्वा गणपतिबिम्बवामहे कविकरीनामवश्यमश्रमम् ज्येष्ठराजब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोदयस्येकसागरम् ओम श्री महागणाधिपतये नमः ओम जय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ईशान्यपतये नमो नमो रुचेभ्यो अर्घेभ्यो पुनःपतये नमो सत्विजाय श्रीमते पतीनां पतये नमो नमो व्याधिने नारायणे नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्येते जगतां पतये नमो नमो नूरायाय कलाविदे क्षेत्राणां पतये नमो नमो सूताय पादं सव्याय सदस्याय नमो शुष्काय हरित्याय नमो लोक्याय गोलभ्याय नमो ऊर्याय सूर्याय नमो पद्माय परमशब्दाय नमो ब्रह्मणाय साधते च नमः अर्घदते कर्णिकदते नमो भक्तेभ्यो देवानां नमो विचेनकेभ्यो नमो विचिन्वकेभ्यो नमः आदिनामपतये नमो नमो मञ्चये परिमञ्चये स्नायुनां पतये नमो नमो विद्यालये परिचराय अन्यानां पतये नमो नमो सुखादिभ्यो सुखागुंसभ्यो मुष्टतां पतये नमो नमो दिनभ्यो नक्षत्रस्य प्रकृतानां पतये नमो नमो कुशीगिने गिरिजाय गुरुत्राणां पतये नमो नमो विष्णुभ्यो दत्तादिभ्यो नमो नमो आत्माने च विदिताय नमो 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 आदिभ्यो विदिताभ्यो नमो नमो मोक्षभ्यो नमो नमो आदिने व्यस्याने नमो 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 समभ्यो जागभ्यो नमो नमो सिद्धभ्यो लाभभ्यो नमो नमो सभाभ्यो सभाभ्यो नमो नमो अश्वेभ्यो सभभ्यो नमः महाज्ञानीभ्यो विद्यान्तेभ्यो नमो नमो राजसम्मतिभ्यो नमो नमो विद्येभ्यो विद्याभ्यो नमो नमो रायेभ्यो प्रातपतिभ्यो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमो महत्तेभ्यो नमो नमो देवेभ्यो नमो नमो देवेभ्यो नमो नमो सेनानीभ्यो नमो नमः क्षत्रियसङ्गीभ्यो नमो नमः चक्षुर्कारेभ्यो नमो नमः कुलालेभ्यो नमो नमः कुलीभ्यो जायेभ्यो नमो निष्कृत्यो तन्नभ्यो नमो नमो प्रलयभ्यो नमो नमः स्वभ्यो नमः नमो भवाय रुद्राय नमः सर्वाय पद्मये नमो नीलग्रीवाय श्रीकण्ठाय नमः पद्मये प्रतिष्ठाय नमः साक्षाय
वीराय चित्रेशाय नमो वीरश्रवाय चेतुमते नमो हस्ताय वामनाय नमो देव वशीये नमो रुद्राय नमो नमो अग्र्याय प्रथमाय आशिने आदित्याय नमः सीत्याय नमो ऊर्ध्याय तावसान्याय नमो स्रोतस्याय नमो ईशाय नमो ज्येष्ठाय कनिष्ठाय नमो पूर्वजाय वज्राय नमो मध्यमाय कल्पाय नमो जगन्याय बुद्ध्याय नमो सोभयाय विश्रयाय नमो याम्याय क्षेम्याय नमो भगवत्याय नमो याम्याय सोभयाय तावसान्याय नमो मध्याय कक्षाय नमो शिवाय नमो आविदाय आदुराय नमो सूराय नमो नमो वर्मिणे वरुदिने नमो विघ्ने कवचने नमो साय सेनाय नमो रुद्राय रामाय नमो विष्णवे वंशाय नमो भूताय प्रीताय नमो शंकरे देवते नमो श्री वेदाय गाय नमो सुताय सत्याय नमो कात्याय नीत्याय नमो सूर्याय तस्याय नमो नात्याय वैशंताय नमो भूताय चावत्याय नमो हस्ताय चावत्याय नमो नमो सेनानीभ्यश्च वो नमो नमो क्षत्रभ्यो संगृहीतृभ्यश्च वो नमो नमो तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्य कर्मरेभ्यश्च वो नमो नमो कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमो विषकृद्यो दन्वकृतभ्यश्च वो नमो नमो मृगुजभ्यश्च निभ्यश्च वो नमो नमो स्वभ्यस्वतपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः प्रवर्तिने च व्युत्तरे च नमः सहस्राक्षाय च दन्वने च नमो नीचाय च निविष्टाय च नमो वीरिष्ठवाय चेषुमते च नमो अश्वाय च वाहनाय नमो बले च नमो विद्याधीजने च नमो अद्यवाय नमस्ते कालियाय नमो शीलाय शीलाय नमो पूर्णाय च अवसान्याय नमो सोमस्याय नमो दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय नमो पूर्वजाय च परजाय नमो मध्यमाय च भगवाय च नमो जगन्याय च बुद्धियाय च नमो शोभस्याय च परिसर्याय च नमो याम्याय च क्षेम्याय च नमो पूर्वर्याय च कल्याय च नमो श्लोक्याय च अवसान्याय च नमो वन्याय च क्षयाय च स्रवाय च प्रतिस्रवाय च नमः आशुषेनाय च आशुरदाय च नमः सूराय चावन्ते च नमो वर्मिने च वरोदिने च बिल्विने च नमः कवचने च नमः सुताय च सुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो दृष्णाय दृष्णवे च प्रमुषाय च नमो दूताय च प्रतिहिताय च नमो विशङ्गनचेषुमते च नमः तीक्ष्णेशिने चायुधने च नमः सुधाय च सुगन्धने च नमो सुत्याय च पत्याय च नमो काट्याय च नीत्याय च नमो सूध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमो कूप्याय चावट्याय च नमो वर्षाय चावट्याय च नमो मेघ्याय च विद्युत्याय च नमो सज्जो जातं प्रपद्यामि सज्जो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमः बलप्रमदनाय नमः सर्वभूतदमनाय मनोन्मनाय नमः अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मो शिवो मे अस्तु सदा शिवो सज्जो जातं प्रपद्यामि सज्जो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वान् भवोद्भवाय नमः
वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय मनोन्मनाय नमः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मो शिवो मे अस्तु सदा शिवो अमृताभिषेको अस्तु गौर्नम्बर लास्ट अच्छन गिरबोतम रीला डाल दिया क्या अमृताभिषेको अस्तु ओम नमस्ते ओम भगवतः नमस्ते अस्तु भगवः यास्ते सर्वं समर्पयते समर्पन्तः उत्तरमानं विसृज्य चण्डीश्वराय नमः चाहिए ओम मामहे तन्नी ओम अतातांग पूजांच करिष्ये ओम महेश्वराय नमः ओम पादौ पूजयामि ओम ईश्वराय नमो जंगे पूजयामि ओम कुमाराय कामरूपाय नमः ओम धरणी पूजयामि ओम हराय नमः भूरो पूजयामि त्रिपुरांतकाय नमः कुक्तं पूजयामि ओम भवाय नमः कटिं पूजयामि ओम व्याघ्रचर्माम्बधराय नमः नाभिं पूजयामि ओम पुरुषति ब्रह्मांडाय नमः ओम उदरं पूजयामि ओम गौरीमनाप्रियाय नमः ओम हृदयं पूजयामि ओम विनागिने नमः हस्तौ पूजयामि ओम नागवता भुजं दण्डाय नमः ओम भुजौ पूजयामि ओम श्रीकण्ठाय नमः ओम कण्ठं पूजयामि ओम विरूपाक्षाय नमः ओम मुखं पूजयामि ओम त्रिनेत्राय नमः ओम नेत्रं पूजयामि ओम रुद्राय नमः ओम ललाटं पूजयामि ओम सर्वेश्वराय नमः ओम शिरं पूजयामि ओम चन्द्रमौळिये नमः ओम मौलिं पूजयामि ओम अर्धनारीश्वराय नमः ओम तरं पूजयामि सोमामहेश्वरस्वामिने नमः ओम सर्वाङ्गानि पूजयामि ओम निधनपतये नमः ओम ओम निधनपतये नमः ओम निधनपतान्तिकाय नमः ओम ऊर्ध्वाय नमः ओम ऊर्ध्वलिङ्गाय नमः ओम हिरण्याय नमः ओम हिरण्यलिङ्गाय नमः ओम सुवर्णाय नमः ओम सुवर्णलिङ्गाय नमः ओम दिव्याय नमः ओम दिव्यलिङ्गाय नमः ओम भवाय नमः ओम भवलिङ्गाय नमः ओम ज्वर सर्वाय नमः ओम सर्वलिङ्गाय नमः ओम शिवाय नमः ओम शिवलिङ्गाय नमः ओम ज्वलाय नमः ओम ज्वललिङ्गाय नमः ओम आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः ओम एतत् सोमुदसुरं सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम् ओम नमः शिवाय ओम महेश्वराय नमः ओम शम्भवे नमः ओम पिनाकिने नमः ओम शशिशेखराय नमः ओम वामदेवाय नमः विरूपाक्षाय नमः कपर्दिने नमः ओम नीललोहिताय नमः ओम शंकराय नमः ओम शूलपाणये नमः ओम कट्वाङ्गिने नमः ओम विष्णुवल्लभाय नमः ओम शिवविष्टाय नमः ओम बकानाथाय नमः ओम श्रीकण्ठाय नमः भक्तवत्सलाय नमः भवाय नमः शर्वाय नमः त्रिलोकेशाय नमः श्रीकण्ठाय नमः शिवप्रियाय नमः ओम रुद्राय नमः ओम कपालिने नमः कौमाय नमः गिरीशाय नमः गिरीशाय नमः महाशेरजनकाय नमः चारुविक्रमाय नमः ओम रुद्राय नमः ओम भूतपते नमः सात्नवे नमः ओम हरिसिद्ध्याय नमः दिगंबराय नमः अष्टमूर्ते नमः ओम अनेकात्मने नमः सात्विकाय नमः शुद्धिविग्रहाय नमः शाश्वताय नमः कंठपर्षिये नमः दियाय नमः ओम पाशविमोचकाय नमः ओम परशुवे नमः ओम देवाय नमः ओम महादेवाय नमः व्ययाय नमः हारये नमः ओम पूषदन्ताविदे नमः ओम दक्षद्वाराहाराय नमः ओम हाराय नमः भगवद्नेत्रविदे नमः ओम अव्यक्ताय नमः सहस्राक्षकाय नमः सहस्रपदवे नमः ओम अपवर्गप्रदायकाय नमः अनन्ताय नमः तारकाय नमः परमेश्वराय नमः ओम श्री भवानी शंकर स्वामिने नमः ओम नानाविध परिमलपत्र
अष्टोशतनामावली पूजां च करिष्ये। ओम भवाय देवाय नमः, सर्वाय देवाय नमः। ओम ईशानाय देवाय नमः, पशुपतये देवाय नमः। ओम रुद्राय देवाय नमः, उग्राय देवाय नमः, भीमाय देवाय नमः, महतो देवाय नमः। ओम भवस्य देवस्य पत्न्ये नमः, सर्वस्य देवस्य पत्न्ये नमः। ओम ईशानस्य देवस्य पत्न्ये नमः। ओम रुद्रस्य देवस्य पत्न्ये नमः, उग्रस्य देवस्य पत्न्ये नमः, भीमस्य देवस्य पत्न्ये नमः, महतो देवस्य पत्न्ये नमः। ओम इति श्री उमामहेश्वर स्वामिने नमः। ओम नानाविध परिमलपत्र अष्टोशतनामावली पूजां संपूर्णं धूपमाघ्रापयामि। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुं विश्वं नारायणं देवमक्षरं परमं पदं विश्वगर्परमान् नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तस्मिन्मुपतिजीवति पतिं विश्वशास्तेष्टवकं शाश्वतकं शिवमच्युतं नारायणमहाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरब्रह्मतत्त्वं नारायणपरः यस्य किञ्चित् सर्वं दृश्यते सूयते विव अन्तर्बहिश्चरः सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रे विश्वशम्भुवम् पद्मकोशप्रतीकाशकं हृदयं चाप्तगोमुखम् अधो निष्ठादिनस्यान्तेनाव्यामुपरितिष्ठति ज्वालमालाकुलं भवति विश्वस्यायतनं महत् स्कन्दकं शिलाभिस्तुलं वद्व्याकोशसन्निभं तस्यान्ते शुश्रुतं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महामज्जिर्विश्वाद्यर्विश्वतोमुखः
सोऽग्रवन्द्विपजन्नारायणवचरकविः दीर्घयो गुणवनस्यायेन स्वयस्तस्यदान सन्तापयति सन्देहमादामतवस्तकः तस्य मध्ये वह्निशिखा अनियोद्दाव्यवस्थितः नीलतो यतमध्यस्था विद्युल्ले देवभास्वर नीलारसूकमद्दन्ते पीताभारासस्यनोपमा तस्याः शिखायाः च परमात्मा व्यवस्थितः स ब्रह्मस्य शिवस्य हरिचेन्द्रसोऽक्षरः परमेश्वरान् यो मां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति यमिन्वान् पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति असौ वै तपन्नतामायतनम् आयतनवान् भवति यो मुष्यतपतः आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपतः आयतनम् आयतनवान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति य चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद यो वामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति य संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद यो प्रतिष्ठितावेद प्रत्येव तिष्ठति किन्दर्विष्णोर्महाबुः गायति किं परायणम् एको यद्धारयद्देवः रेदति रोदसी उभे वाताः विष्णो परमबाहुः अक्षरादित्युच्यते त्रिपदरायद्देवः यद्विष्णोरेकमुत्तमम् आदपुष्पप्रदपुष्पम् बुद्धमानमसन्तम आदित्ये चन्द्रवर्णानां गर्भमादेव्यप्नुमानम् इतसप्तकं सूर्यगतं चन्द्रमायरतं कृति वारानं जनयाग्रेह्यं य एको रुद्र उच्यते राजाधिराजाय प्रसन्नसायिने नमो वयमये शरणाय गुणये सरेकामानाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तःक्षरदिषु भूतेषु गुहायां विश्वमूर्तिषु तं यज्ञः संवशत्कारस्त्वमिन्द्रस्त्वं विष्णुस्त्वं कृष्णस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वं तदामहो ज्योतिषसोमृतं ब्रह्मभूर्भुवस्सुरम्
पदं वे विष्णवे चतुर्निर्भवति यज्ञो वै विष्णुः होत्तजुहाति यज्ञाय स्वाहा प्रतिष्ठायै स्वायेति ऋतकं सत्यं परब्रह्मं पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेक्षं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् पुरुषस्य विश्वसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो शृङ्गः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो प्रचोदयात्